मदद्विदं हरिः ज्ञात्वास्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुनाभस्पर्शबालं कृपया कपोले सवैतदैव प्रतिपादितां गिरं दैवीं परिज्ञातपरात्मनन्मयः तं भक्तिभावोऽभ्यदृणाद सत्वरं परिश्रुतो श्रवसंध्रुवक्षितिः मेल 12 श्लोकं ध्रुवस्तुति ध्रुवोवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्नेदमात्मशक्त्या मायाख्ययोरुगुणया महदाब्ध्यशेषं सृष्ट्वा नमिष्य पुरुषस्तदसद्गुणेषु नानेवदारुषु विभावसुमद्विभासि तद्दत्तया वैनयेनमचष्टविश्वं सुप्तप्रबुद्धैव नाथ भवत्प्रपन्नः तस्यापवर्गशरणं तव पादमूलं विस्मर्यते कथमार्तबन्धो नूनं विमुष्टमतयस्तपमायाते ये त्वां भवाप्ये विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरये विनृणां या निर्वृतिस्तनुभृतां तव पादपद्मध्यानादि भवज्जनकथाश्रवणेन वा स्यादि सा ब्रह्मणि सुमहिमन्यविनाथमाभूते किं त्वं दगासिरुलितादि वदतां विमानादि भक्तिं बहुप्रवहतां त्वयि मे प्रसङ्गः भूयादनन्तमहताममलाशयानां येनाञ्जसुल्बनमरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः तेन स्मरन्ति अतितरां प्रियमीशमर्त्यं ये चात्मदः सुतसुहृद्गृहवित्तदाराः ये त्वज्जनाः भवदीयपदारविन्दसौगन्ध्यलुब्धहृदयेषु मृगप्रसङ्गाः त्रिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सततद्विशेषं रूपं स्थविष्ठमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः अल्पान्तये तदखिलं जठरेण गृह्णन्मीशेदे पुमान् स्वदृगनन्दसखस्तदङ्गे यन्नाभिसन्धु मुरुगाञ्जनला लोकपद्मगर्भेद्युमाने भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविबुद्धात्मा गूढस्थादिपुरुषो भगवान् स्थितीशः यद्बुद्ध्यवस्थितमखण्डितया सुदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्तास् आस्येन् यस्मिन् विरुद्धगतयो ह्यनिशं वदन्ति विद्यादयो विविधशक्तया अनुभूव्यादि तद्ब्रह्मविश्वभवमेकमनन्दमाद्यमानन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तपपादपद्ममाशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवाने परिपादिदीनानि वाश्रेव वत्सकमनुग्रहकातरोऽस्मान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्